ॐ नमो भगवते वासुदेवाय। अथ दशमोऽध्यायः। श्रीशुक उवाच। खट्वाङ्गाद्दीर्घबाहुश्च रघुस्तस्मात् पृथुस्रवाः अजस्ततो महाराजस्तस्माद्दशरथोऽभवत्। तस्यापि भगवानेश साक्षात् ब्रह्ममयो हरिः अंशांशेन चतुर्धागात् पुत्रत्वं प्रार्थितः सुरैः। रामलक्ष्मणभरत शत्रुघ्न इति संज्ञया तस्यानुचरितं राजन् नृषिभिस्तत्त्वदर्शिभिः। श्रुतं हि वर्णितं भूरि त्वया सीतापतेर्मुहुः। गुरुवर्थे त्यक्तराज्यो व्यचरदनुवनं पद्मपद्भ्यां प्रियायाः पाणिस्पर्शाक्षमाभ्यां मृजितपथरुजो यो हरीन्द्रानुजाभ्यां वैरूप्याच्छूर्पणख्याः प्रियविरहरुषा रोपितभ्रूविजृम्भ। त्रस्ताब्धिर्बद्धसेतुः खलदवदहनः कोसलेन्द्रोऽवतान्नः। विश्वामित्राध्वरेयेन मारीचाद्या निशाचराः पश्यतो लक्ष्मणस्यैव हता नैरृतपुङ्गवाः। यो लोकवीरसमितौ धनुरैषमुग्रम् सीता स्वयंवरगृहे त्रिशतोपनीतम् आदाय बालगजलील इवेक्षुयष्टिम् सज्जीकृतं नृपविकृष्य बभञ्ज मध्ये। जित्वानुरूपगुणशीलवयोऽङ्गरूपां सीताभिधां श्रियमुरस्यभिलब्धमानां मार्गे व्रजन् भृगुपतेर्व्यनयत् प्ररूढं दर्पं महीमकृतयस्त्रिरराजबीजां। यः सत्यपाशपरिवीतपितुर्निदेशं स्त्रैणस्य चापि शिरसा जगृहे सभार्यः। राज्यं श्रियं प्रणयिनः सुहृदो निवासं त्यक्त्वा ययौवनमसूनिव मुक्तसङ्गः। रक्षः स्वसुरव्यकृतरूपमशुद्धबुद्धेस्तस्याः खरत्रिशिरदूषणमुख्यबन्धून् जघने चतुर्दशसहस्रमपारणीय कोदण्डपाणिरटमान उवास कृच्छ्रम्। सीताकथाश्रवणदीपितहृच्छयेन सृष्टं विलोक्य नृपते दशकन्धरेण जघनेऽद्भुतेन वपुषा श्रमतोपकृष्टो मारीचमासु विशिखेन यथाकमुग्रः। रक्षोधमेन वृकवद विपिने समक्षं वैदेहराजदुहितरयपयापितायां भ्रात्रा वने कृपणवत्प्रियया वियुक्तः स्त्रीसङ्गिनां गतिमिति प्रथयन्श्चचार। दग्ध्वात्मकृत्य हतकृत्यमहन् कबन्धं सख्यं विधाय कपिभिर्दयिता गतिं तैः। बुद्ध्वाथ बालिनिहते प्लवगेन्द्रसैन्यैर्वेलामगात् समनुजो जभवार्चिताङ्घ्रिः। यद्रोषविभ्रमविवृत्तकटाक्षपात सम्भ्रान्तनक्रमकरो भयगीर्णघोषः। सिन्धुः शिरस्य रहणं परिगृह्यरूपी पादारविन्दमुपगम्य बभाष एतत्। न त्वां वयं जडधियो नुविदामभूमन् कूटस्थमादिपुरुषं जगतामधीशम्। यत् सत्त्वतः सुरगणा रजसः प्रजेशा मन्योश्च भूतपतयः स भवान् गुणेशः। कामं प्रयाहि जहि विस्रवसो वमेऽहं
त्रैलोक्यरावणमवाप्नुहि वीरपत्नीं बध्नीहि सेतुमिह ते यशसो वितत्यै गायन्ति दिग्विजयिनो यमुपेत्य भूपाः बद्धो दधौ रघुपतिर्विविधाद्रिकूटैः सेतुं कपीन्द्रकरकम्पितभूरुहाङ्गैः सुग्रीवनीलहनुमत्प्रमुखैरनीकैर्लङ्कां विभीषणदृशा विशदग्रदग्धां सा वानरेन्द्रबलरुद्धविहारकोष्ठ श्रीद्वारगोपुरसदो बलभीविटङ्का निर्भज्यमानधिषणध्वजहेमकुम्भ शृङ्गाटका गजकुलैर्हर्दिनीवघूर्णा रक्षः पतिस्तदवलोक्य निकुम्भकुम्भ धूम्राक्षदुर्मुखसुरान्तनरान्तकादीन् पुत्रं प्रहस्तमतिकाय विकम्पनादीन् सर्वानुगान् समहिनो दथ कुम्भकर्णं तां यातुधानपृतनामसि शूलचाप प्रासर्ष्टिशक्तिशरतोमरखड्गदुर्गां सुग्रीवलक्ष्मणमरुत्सुतगन्धमाद नीलाङ्गदर्क्षपनसादिभिरन्वितोगात् तेनीकपारघुपतेरभिपत्य सर्वे द्वन्द्वं वरूथमिभपत्तिरथाश्वयोधैः जघनुर्द्रुमैर्गिरिगदेषुभिरङ्गदाद्याः सीताभिमर्शहतमङ्गलरावणेशान् रक्षः पतिः स्वबलनष्टिमवेक्ष आरुह्य यानकमथाभिससार रामं स्वः स्यन्दने द्युमतिमातलिनोपनीते बिभ्राजमानमहनन्निशितैः क्षुरप्रैः रामस्तमाह पुरुषादपुरीशयन्नः कान्तासमक्षमसतापहृता स्ववत्ते त्यक्तत्रपस्य फलमद्य जुगुप्सितस्य यच्छामि काल इव कर्तुरलङ्घ्य वीर्यः एवं क्षिपन् धनुषि सन्धितमुत्ससर्ज बाणं सवज्रमिव तद्धृदयं बिभेद सोऽसृग्वमन्दसमुखैर्न्यपतद्विमानाद् धाहेति जल्पतिजने सुकृतीवरिक्तः ततो निष्क्रम्य लङ्काया यातु धान्यः सहस्रशः मन्दोदर्या समं तस्मिन् प्ररुदत्यौपाद्रवन् स्वान् स्वान् बन्धून् परिष्वज्य लक्ष्मणेषुभिरर्दितान् रुरुदुः सुस्वरं दीना घ्नन्त्यात्मानमात्मना हा हताः स्म वयं नाथ लोकरावण रावण कं यायाच्छरणं लङ्का त्वद्विहीना परार्दिता नैवं वेद महाभाग भवान् कामवशं गतः तेजोनुभावं सीताया येन नीतो दशामिमां कृतैषा विधवा लङ्का वयं च कुलनन्दन देहः कृतोन्नं गृध्राण मात्मा नरकहेतवे श्रीशुक उवाच स्वानां विभीषणश्चक्रे कोसलेन्द्रानुमोदितः पितृमेधविधानेन यदुक्तं साम्प्रदायिकं ततो ददर्श भगवान् शोकवनिकाश्रमे क्षामां स्वविरहव्याधिं सिंसपामूलमास्थितां रामः प्रियतमां भार्यां दीनां वीक्षान्वकम्पत आत्मसन्दर्शनाह्लाद विकसन्मुखपङ्कजाम् आरोप्यारुरुहेयानं भ्रातृभ्यां हनुमद्युतः विभीषणाय भगवान् दत्त्वा रक्षो गणेशतां लङ्कामायुश्च कल्पान्तं ययौ चीर्णव्रतः पुरीं
अवकीर्यमाणः कुसुमैर्लोकपालार्पितैः पथि उपगीयमानचरितः शतधृत्यादिभिर्मुदा गोमूत्रयावकं श्रुत्वा भ्रातरं वल्कलाम्बरं महाकारुणिकोऽतप्यज जटिलं स्थण्डिलेशयं भरतः प्राप्तमाकर्ण्य पौरामात्यपुरोहितैः पादुके शिरसिन्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्वशिबिराद् गीतवादित्रनिः स्वनैः ब्रह्मघोषेण च मुहुः पठद्भिर्ब्रह्मवादिभिः स्वर्णकक्षपताकाभिर्हैमैश्चित्रध्वजैरथैः सदस्वैरुक्मसन्नाहैर्भटैः पुरटवर्मभिः श्रेणीभिर्वारमुख्याभिर्भृत्यैश्चैव पदानुगैः पारमेष्ठ्यान्युपादाय पण्यान्युच्चावचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्नहृदये क्षणः पादुके न्यस्य पुरतः प्राञ्जलिर्बाष्पलोचनः तमाश्लिष्य चिरं दोर्भ्यां स्नापयन्नेत्रजैर्जलैः रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येऽर्हसत्तमाः तेभ्यः स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुन्वन्त उत्तरासङ्गान् पतिं वीक्ष्य चिरागतम् उत्तराः कोसलामाल्यैः किरन्तो न नृतुर्मुदा पादुके भरतो गृह्णाच् चामरव्यजनोत्तमे विभीषणः स सुग्रीवः श्वेतच्छत्रं मरुत्सुतः धनुर्निषङ्गान् शत्रुघ्नः सीतातीर्थकमण्डलुम् अबिभ्रदङ्गदः खड्गं हैमं चर्मर्क्षराण नृप पुष्पकस्थोन्वितः स्त्रीभिः स्तूयमानश्च बन्दिभिः विरेजे भगवान् राजन् ग्रहैश्चन्द्रैवोदितः भ्रातृभिर्नन्दितः सोऽपि सोत्सवां प्राविशत पुरीं प्रविश्य राजभवनं गुरुपत्नीः स्वमातरं गुरून् वयस्या वरजान् पूजितः प्रत्यपूजयत् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणांस्तन्वैवोत्थिताः आरोप्याङ्केऽभिषिञ्चन्त्यो बाष्पौघैर्बिजहुः शुचः जटानिर्मुच्य विधिवत् कुलवृद्धैः समं गुरुः अभ्यसिञ्चद यथैवेन्द्रं चतुः सिन्धुजलादिभिः एवं कृतशिरः स्नानः सुवासाः स्रग्व्यलङ्कृतः स्वलङ्कृतैः सुवासोभिर्भ्रातृभिर्भार्यया बभौ अग्रहीदासनं भ्रात्रा प्रणिपत्य प्रसादितः प्रजाः स्वधर्मनिरता वर्णाश्रमगुणान्विताः जुगोपपितृवद रामो मेनिरे पितरं च तं त्रेतायां वर्तमानायां कालः कृतसमोऽभवत् रामे राजनि धर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुघासन् प्रजानां भरतर्षभ नाधिव्याधिजराग्लानि दुःखशोकभयक्लमाः मृत्युश्चानिच्छतां नासीद् रामे राजन्यधोक्षजे एकपत्नी व्रतधरो राजर्षिचरितः शुचिः स्वधर्मं गृहमेधीयं
शिक्षयन् स्वयमाचरत् प्रेम्णानुवृत्त्या शीलेन प्रश्रयावनता सती धिया ह्रिया च भावज्ञ भर्तुः सीताहरन् मनः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः।